ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच एवं गतेऽथ सुद्युम्ने मनुर्वैवस्वतः सुते पुत्रकामस्तपस्तेऽपि यमुनायां शतं समाः। ततो यजन्मनुर्देवमपत्यार्थं हरिं प्रभुम् इक्ष्वाकुपूर्वजान् पुत्रान् लेभे स्वसदृशान् दश। पृषद्रस्तु मनोः पुत्रो गोपालो गुरुणा कृतः पालयामास गायत्तो रात्र्यां वीरासनव्रतः। एकदा प्राविशद्गोष्ठं शार्दूलो निशिवर्षति शयाना गाव उत्थाय भीतास्ता बभ्रमुर्व्रजे। एकां जग्राह बलवान् स चुक्रोशभयातुरा तस्यास्तत्क्रन्दितं श्रुत्वा पृषद्रोऽभिससारः खड्गमादाय तरसा प्रलीनोदुगणे निशि अजानन्नः नद्बभ्रोः शिरः शार्दूलशङ्कया। व्याघ्रोऽपि विकृणश्रवणो निस्त्रिंशाग्राहतस्ततः निश्चक्रामभृशम्भीतो रक्तं पथि समुत्सृजन् मन्यमानो हतं व्याघ्रं पृषद्रः परवीरः अद्राक्षेत् स्वहतां बभ्रुं व्युष्टायां निशिदुःखितः। तं सशापकुलाचार्यः कृतागसमकामतः नक्षत्रबन्धुः शूद्रस्त्वं कर्मणा भविता मुना। एवं सप्तस्तु गुरुणा प्रत्यगृह्णात् कृताञ्जलिः अधारयद्व्रतं वीर ऊर्ध्वरेता मुनिप्रियाम्। वासुदेवे भगवति सर्वात्मनि परेमले एकान्तित्वं गतो भक्त्या सर्वभूतसुहृत्समः विमुक्तसङ्गः शान्तात्मा संयताक्षो परिग्रहः यदृच्छयोपपन्नेन कल्पयन् वृत्तिमात्मनः। आत्मन्यात्मानमाधाय ज्ञानतृप्तः समाहितः विचचार महीमेतां जडान्धबधिराकृतिः। एवं वृत्तो वनं गत्वा दृष्ट्वा दावाग्निमुत्थितं तेनोपयुक्तकरणो ब्रह्म प्राप परं मुनिः। कविः कनीयान् विषयेषु निःस्पृहो विसृज्य राज्यं सह बन्धुभिर्वनं निवेश्य चित्ते पुरुषं स्वरोचिषं विवेश कैशोरवयाः परं गतः। करुषान् मानवादासन् कारुषाः क्षत्रजातयः उत्तरापथगोप्तारो ब्रह्मण्या धर्मवत्सलाः धृष्टाद्धार्ष्टमभूत् क्षत्रं ब्रह्मभूयं गतं क्षितौ नृगस्य वंशः सुमतिर्भूतज्योतिस्ततो वसुः। वसोः प्रतीकस्तत्पुत्र ओघवानोघवत्पिता कन्या चौघवती नाम सुदर्शन उवाहतां चित्रसेनो नरिष्यन्ता दृक्षस्तस्य सुतोऽभवत् तस्य मेढ्वांस्ततः कूर्च इन्द्रसेनस्तु तत्सुतः।
वीतिहोत्रस्त्विन्द्रसेनात् तस्य सत्यस्रवा अभूत् उरुस्रवाः सुतस्तस्य देवदत्तस्ततोऽभवत् ततोऽग्निवेश्यो भगवानग्निः स्वयमभूत् सुतः कानेन इति विख्यातो जातु कर्ण्यो महान् ऋषिः ततो ब्रह्मकुलं जातमग्निवेश्यायनं नृप नरिष्यन्तान्वयः प्रोक्तो दिष्टवंशमतः शृणु नाभागो दिष्टपुत्रोऽन्यः कर्मणा वैश्यतां गतः भलन्दनः सुतस्तस्य वत्सप्रीतिर्भलन्दनात् वत्सप्रीतेः सुतः प्रांशुस्तत्सुतं प्रमतिं विदुः खनित्रः प्रमतेस्तस्मात् चाक्षुषोऽथ विविंशतिः विविंशतिसुतो रम्भः खनिनेत्रोऽस्य धार्मिकः करन्धमो महाराज तस्यासीदात्मजो नृप तस्यावीक्षितसुतो यस्य मरुत्तश्चक्रवर्त्यभूत् संवर्तो याजयत् यं वै महायोग्यं गिरः सुतः मरुत्तस्य यथा यज्ञो न तथान्यस्य कश्चन सर्वं हिरण्मयं त्वासीत् यत्किञ्चिच्चास्य शोभनम् अमाद्यदिन्द्रः सोमेन दक्षिणाभिर्द्विजातयः मरुतः परिवेष्टारो विश्वे देवाः सभासदः मरुत्तस्य तमः पुत्रस्तस्यासीद्राज्यवर्धनः सुधृतिस्तत्सुतो यज्ञे सौधृतेयो नरः सुतः तत्सुतः केवलस्तस्मात् बन्धुमान् वेगवांस्ततः बन्धुस्तस्याभवद्यस्य तृणबिन्दुर्महीपतिः तं भेजेलम्बुसा देवी भजनीयगुणालयं वराप्सरा यतः पुत्राः कन्या चेदविडाभवत् तस्यामुत्पादयामास विस्रवाधनदं सुतं प्रादाय विद्यां परमा मृषिर्योगेश्वरात् पितुः विशालः शून्यबन्धुश्च धूम्रकेतुश्च तत्सुताः विशालो वंशकृत् राजा वैशालीं निर्ममे पुरीम् हेमचन्द्रः सुतस्तस्य धूम्राक्षस्तस्य चात्मजः तत्पुत्रात् संयमादासीत् कृशाश्वः सह देवजः कृशाश्वात् सोमदत्तोऽभूत् योऽश्वमेधैरिडस्पतिम् इष्ट्वा पुरुषमापाग्र्यां गतिं योगेश्वराश्रितः सौमदत्तिस्तु सुमतिस्तत्सुतो जनमेजयः एते वैशालभूपालास्तृणबिन्दोर्यशोधराः। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।